स्वागतम् अत्र भवताम्। अप्पय्य दीक्षितेन विद्यानाथस्य उपमालक्षणं खण्ड्यते। विद्यानाथेन उपमालक्षणे अनेकानि पदानि प्रयुक्तानि। तत्र एकं पदं वर्तते भिन्नेन इति। तो भिन्नेन इति पदस्य प्रयोगः विद्यानाथेन यः कृतः स समीचीनः नास्ति इति अप्पय्य दीक्षितः प्रतिपादयति। पूर्वं भवद्भिः अवलोकितं यत् स्वतः सिद्धेन इति यत् पदं प्रयुक्तं तस्य पदस्य प्रयोगेण के दोषाः विद्यानाथस्य उपमालक्षणे समायाताः एतत् पूर्वं प्रतिपादितम्। अद्य प्रतिपाद्यते यत् भिन्नेन इति विशेषणं दत्तं तेन कः दोषः भवति। अप्पय्य दीक्षितः कथयति अनेन विशेषणेन विद्यानाथोक्तस्य उपमालक्षणस्य उपपादकोपमायां रसनोपमायां परस्परोपमायां अन्यधर्मिकोपमायां च अव्याप्तिः भवति। एवं उपमालक्षणे भिन्नेन इति पदम यदि दीयते तदा एकदा इति यत् पदं प्रयुक्तं तस्य पदस्य वैयर्थ्यं भवति। एवं भिन्नेन इति पदप्रयोगेन उपमालक्षणे उपमालक्षणस्य अव्याप्तिः प्रदर्श्यते। एवं च एकदा इति उपमालक्षणे प्रयुक्तस्य पदस्य वैयर्थ्यं च साध्यते अप्पय्य दीक्षितेन। एतदेव अत्र विचार्यते। चित्रमीमांसायाः पंक्तिः अस्ति भिन्नेन इति अनन्वय व्यावृत्त्यर्थम् उपात्तम् अपि अयुक्तम्। भिन्नेन इति अन्येन इत्यस्य विशेषणं वर्तते, अर्थात उपमानस्य विशेषणं वर्तते। उपमायाम् उपमानम् उपमेयात् भिन्नं भवेत्। तब भिन्नेन अन्येन उपमानेन वर्ण्यस्य उपमेयस्य साधर्म्यम् उपमा इति सामान्येन वाक्यार्थः तत्र भवति। भिन्नेन इति पदप्रयोगस्य प्रयोजनं विद्यानाथेन उक्तम् अनन्वयालंकारे लक्षणस्य अतिव्याप्तिः न स्यात्। अनन्वयालंकारे अतिव्याप्तेः वारणं भिन्नेन इति पदस्य प्रयोजनं वर्तते। एतद्विषये अप्पय्य दीक्षितः कथयति कि अनन्वयस्य व्यावृत्तये अनन्वये उपमालक्षणस्य
अतिव्याप्तिं वारयितुं भिन्नेन इति यत् पदं प्रयुक्तं तत् अयुक्तं वर्तते, युक्तियुक्तं नास्ति, उचितं नास्ति। तत्र कारणं किं वर्तते? उपपादकोपमायाम् अव्याप्तिः भवति। एका उपमा भवति या उपपादिका भवति। कस्यचित् वाक्यार्थस्य साधिका भवति, तो सा उपमा उपपादकोपमा उच्यते। अस्य उदाहरणम् अप्पय्य दीक्षितेन प्रदर्श्यते। कुमार संभवस्य प्रसिद्धम् एतत् पद्यम्। तत् पद्यं वर्तते, अनन्तरत्न प्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्, एको हि दोषो गुणसन्निपाते निमज्जतिन्दो किरणेष्विवाङ्कः। अस्य अर्थः वर्तते, हिमालये सर्वे गुणाः सन्ति। हिमालयस्य वर्णनम् अत्र अस्ति, किन्तु तत्र एकः दोषः वर्तते, हिमं वर्तते। हिम कारणात् तत्र शैत्यम् अधिकं भवति। हिमालयः अनन्तानां रत्नानां प्रभवः वर्तते, उत्पत्तिः स्थानं वर्तते। किन्तु हिमम् एव तत्र दोषः अस्ति। महाकवि कालिदासः वदति, अनन्तरत्न प्रभवः यः वर्तते हिमालयः, तस्य हिमं सौभाग्य विलोपि न जातम्। हिम कारणात् हिमालयस्य सौभाग्यस्य सौन्दर्यस्य लोपः न जातः। अर्थात् हिमं सौभाग्यलोपस्य कारणं न अभवत्। अत्र प्रश्नः भवति यत् हिमेन कथं न हिमालयस्य सौभाग्यस्य लोपः जातः। यतो हि हिमकारणात् तत्र तु भवति शैत्याधिक्यम्। त एतत् प्रतिपादयितुं पद्यस्य उत्तरार्धे उपमा दीयते। यथा चन्द्रस्य किरणाः अनेकाः भवन्ति, तत्र किरणेषु पतितः अङ्कः यः वर्तते, कलङ्कः, स कलङ्कः चन्द्रस्य शोभायाः तिरस्कारं कर्तुं न प्रभवति। यथा तथैव हिमालये अनेके रत्नादयः गुणाः सन्ति। तेषां गुणानां मध्ये हिमरूपं यदि हिमरूपं दोषम् अधिकृत्य न वक्तुं शक्यते यत् तस्य सौभाग्यलोपः भवति। हिमं सौभाग्यलोपे सौन्दर्यलोपे न प्रभवति। तो अस्ति एको हि दोषः हि, यस्मात् कारणात् गुणसन्निपाते गुणानां समूहे एकः दोषः निमज्जति, मग्नः भवति, स्वकार्यकरणे समर्थः न भवति, गुणानां प्रभावेन अभिभूतः भवति। तो गुणसन्निपाते एकः दोषः निमज्जति। कथं? तर्हि उपमा दीयते, इन्दोः किरणेषु
अंकः इव इंदुः किरणेषु अंकः यथा निमज्जति एवं किरणाः अत्र उपमानानि सन्ति। गुणाः ये सन्ति रत्नादयः सामान्यरूपेण सर्वे गुणाः ते अत्र उपमेयाः सन्ति। एवं अंकः यः वर्तते स उपमानं वर्तते, चन्द्रस्य कलङ्कः उपमानं वर्तते, उपमेयः भवति दोषः, दोष सामान्यम् उपमेयं भवति। तर्हि किरणैः उपमिताः ये गुणाः सन्ति तेषां गुणानां समूहे पतितः एकः दोषः कस्यचित् सौभाग्यलोपस्य कारणं न भवति, स गुणप्रभावेण अभिभूतः भवति इति कारणात् हिमं हिमालयस्य सौभाग्यलोपस्य कारणं नाभवत्। उत्तरार्धगता या उपमा वर्तते किरणैः गुणानाम् उपमा एवं अंकेन कलंकेन दोषस्य उपमा, तो ऐसा उपमा पूर्वार्धस्य साधनात् उपपादिका उपमा उच्यते। अप्पय्य दीक्षितः वदति अत्र विद्यानाथ उपमालक्षणस्य अव्याप्तिः भवति, यतो हि अत्र उपमेयाः सन्ति गुणाः एवं उपमेयः अस्ति दोषः। तो दोष सामान्यम एवं गुण सामान्यम अत्र उपमेयं भवति। उपमानं भवति गुण विशेषः किरणः, दोष विशेषः अंकः कलंकः। अत्र उपमानोपमेययोः सामान्य विशेष भावः वर्तते। तो अत्र सामान्य विशेष भावः यत्र भवति तत्र अभेदः स्वीक्रियते, भेदः न भवति, यतो हि निर्विशेषं न सामान्यं, सामान्य विशेष रहितं न भवति। तो अत्र किरण रूपस्य गुण विशेषस्य एवं सामान्य गुणस्य यत् सादृश्यं वर्णितं तत्र सामान्य गुण रूपेभ्यः उपमेयेभ्यः किरण रूपेषु उपमानेषु भिन्नता नास्ति, भेदः नास्ति। तस्मात् कारणात् अत्र विद्यानाथ लक्षणस्य उपमा लक्षणस्य व्याप्तिः न भवति, अव्याप्तिः भवति। सामान्य विशेषयोः अभेदः एव स्वीक्रियते। यथा मनुष्यः ब्राह्मणः, अत्र मनुष्यत्व मनुष्य शब्देन मनुष्यत्वेन ब्राह्मणः उच्यते। ब्राह्मण
शब्देन ब्राह्मणत्वेन ब्राह्मणः उच्यते, किंतु मनुष्य ब्राह्मणयोः सामान्य विशेष भावः वर्तते, यतः अभेदः एव स्वीक्रियते। तर्हि अत्र उपमानोपमेययोः सामान्य विशेष आत्मकत्वात् सामान्ये सर्वेषां विशेषाणाम् अंतर्भावात् भेदः अत्र नास्ति उपमानोपमेययोः। अतः भिन्नेन इति यदि पदं दीयते तर्हि उपपादकोपमायाम् अव्याप्तिः भवति। तदेव उच्यते इति अस्याम् उपपादकोपमायाम् उपपादिका पूर्वार्धस्य साधिका या वर्तते उपमा, तस्याम् अव्याप्तेः कारणात् भिन्नेन इति पदम् अयुक्तं वर्तते। यतः तत्र अत्र पद्ये उपमेय दोष गुण सामान्यांतर्गतानाम् उपमेयः यः दोषः उपमेयः उपमेयं यत् वर्तते दोष सामान्यम्, एवं उपमेयं यत् वर्तते गुण सामान्यम्, तयोः अंतर्गतानाम् तयोः कुक्षौ प्रविष्टानाम् उपमानानां दोष गुण विशेषाणाम्, मने दोष विशेष रूपः कलंक रूपः यः कलंक रूपः यः अर्थः उपमानं वर्तते, एवं गुण विशेष रूपः यः किरणः तस्य तद्भिन्नत्वाभावात् ताभ्याम उपमेय सामान्यात् उपमेय दोष सामान्यात् एवं उपमेय गुण सामान्यात् भिन्नत्वं नास्ति। तो उपमेय दोष गुण सामान्यांतर्गतानाम उपमानानाम और दोष गुण विशेषाणाम कलंक किरणानाम तद भिन्नत्वाभावात्, अर्थात तयोः अत्र भेदः नास्ति, अर्थात किरणानाम उपमानानाम अंकस्य च उपमानस्य गुणेभ्यः गुण सामान्यात् उपमानात् एवं गुण सामान्यात् उपमेयात् एवं दोष सामान्यात् उपमेयात् भेदः नास्ति। दोष सामान्यात् कलंक रूपे दोष विशेषे भेदः नास्ति, एवं च गुण सामान्य रूपात् उपमेयात् किरण रूपेषु गुणेषु गुण विशेषेषु भेदः नास्ति, सामान्य विशेषयोः अभेदस्य स्वीकारात्। तर्हि भिन्नेन इति पदं यत् प्रयुक्तं तेन सूचितं यदत्र भिन्नेन इति पदं प्रयुज्यते तो उपपादिका या भवति उपमा, यथा कुमार संभवे हिमालय वर्णने तत्र अव्याप्तिः भवति उपमालक्षणे। पुनः यदि कश्चित् अत्र ब्रूयात् यत् भिन्नेन इत्यनेन एतद् विवक्षितं यत् उपमेयतावच्छेदकम् एवं च उपमानतावच्छेदकम् भिन्नं भवेत्। उपमेयता याः अवच्छेदकः यः धर्मः
तस्मात् भिन्नः यः वर्तते उपमानतायाः अवच्छेदकः धर्मः तेन भिन्नेन धर्मेण अवच्छिन्नत्वम् उपमाने यदस्ति तदेव उपमेयाद् भिन्नत्वम् अत्र स्वीकृतम्। भवन्तः जानन्ति उपमेयतायाः अवच्छेदकं भवति उपमानतायाः अवच्छेदकं भवति। यथा चंद्र इव मुखं सुंदरम। अत्र मुखं वर्तते उपमेयम्। उपमेयता भवति मुखे। तो उपमेयतावच्छेदकं वर्तते मुखत्वम्। एवं चंद्रः वर्तते उपमानं चंद्रे भवति उपमानता। अतः उपमानतायाः अवच्छेदकं चंद्रत्वं भवति। एवं मुखरूपात् उपमेयात् चंद्र रूपे उपमाने भिन्नत्वं नाम किं वर्तते तर्हि एतद् भिन्नत्वं स्वीकरणीयं यत् उपमेयतावच्छेदकात् भिन्नं यत् वर्तते उपमानतावच्छेदकं चंद्रत्वं तेन चंद्रत्वेन अवच्छिन्नत्वं यत् चंद्रे वर्तते तदेव अवच्छिन्नत्वं चंद्ररूपस्य उपमानस्य तस्मात् उपमेयात् भिन्नत्वं कथ्यते। एवं यदि स्वीक्रियते तर्हि उपपादकोपमायाम् अतिव्याप्ति ही अव्याप्ति ही न भवति विद्यानाथस्य उपमा लक्षणस्य। यतो हि उपमानतावच्छेदकं भवति तत्र किरणत्वम्। उपमानतावच्छेदकं भवति अंकत्वं कलंकत्वम्। उपमेयतावच्छेदकं भवति गुणत्वं गुणसामान्यं गुणत्वम्। एवं उपमेयतावच्छेदकं भवति दोषत्वं दोषसामान्यम्। तर्हि अत्र किरण रूपम यत् वर्तते उपमानम तत्र या वर्तते उपमानता तस्याः उपमानतायाः अवच्छेदकं यत् वर्तते किरणत्वम्। तस्मात् किरणत्वात् अवच्छेदकात् भिन्नं वर्तते गुणत्वम् यत् उपमानतावच्छेदकं भवति। तो उपमानतावच्छेदकं यत् वर्तते गुणत्वं यत् उपमेयतावच्छेदकात् किरणत्वात् भिन्नं वर्तते तेन अवच्छिन्नत्वं गुणे भवति। अतः गुणे किरण रूपात् उपमेयात् भिन्नत्वं वर्तते। एवमेव अंकः अत्र वर्तते उपमानम्। तत्र भवति उपमानता तस्याः अवच्छेदकं भवति अंकत्वम्। तो उपमेयतावच्छेदकं यत् वर्तते अंकत्वम् ततः भिन्नं वर्तते उपमानतावच्छेदकम्। उपमानतावच्छेदकं भवति दोषत्वम्। दोषो हि उपमानं वर्तते दोषो हि वर्तते उपमेयम्। उपमेयः वर्तते दोषः तस्मिन् अस्ति उपमेयता। अतः उपमेयतावच्छेदकं
दोषत्वम् अत्र भवति, दोष सामान्यं भवति। तेन अवच्छिन्नत्वं दोषे वर्तते, अतः अंकरूपात् उपमानात् भिन्नत्वं दोषेश अस्ति। एवं अवच्छेदक भेदेन दोषाद भेदः वर्तते अंके, एवं अवच्छेदक भेदेन गुणात् भेदः वर्तते किरणेषु। अर्थात उपमानतावच्छेदकं किरणत्वं भिन्नं वर्तते, एवं उपमेयतावच्छेदकं गुणत्वं गुणसामान्यं पृथक् वर्तते। अतः किरणरूपाद् उपमेयात् भिन्नत्वम् अस्ति। भिन्न ततः किरणरूपात् उपमेयात् किरणरूपात् उपमानात् भिन्नेन गुणेन किरणरूपस्य अत्र किरणरूपात् उपमानात् भिन्नस्य वर्णनीयस्य गुणस्य सादृश्यं वर्णितम्। एवं अंकरूपात् भिन्नात् अंकरूपात् उपमानात् भिन्नः यः वर्तते दोषः, तत्र अंकस्य सादृश्यं वर्णितम्। एवं वक्तुं शक्यते यत् किरणरूपम् उपमानं गुणरूपात् उपमेयात् अत्र भिन्नं वर्तते। एवं दोषरूपात् उपमेयात् अंकरूपम् उपमानं भिन्नं वर्तते अवच्छेदक भेदात्। अतः भिन्नेन इत्यनेन अवच्छेदक भेदः विवक्षितः वर्तते विद्यानाथस्य। अतः कश्चन दोषः नास्ति। तर्हि अपैदीक्षितः वदति एतदपि न युक्तम्। अथ यदि एवं मन्यते यत् उपमेयतावच्छेदक भिन्नोपमानतावच्छेदकावच्छिन्नत्वम् एव उपमानस्य तद्भिन्नत्वम्, तस्मात् अर्थात उपमेयात् भिन्नत्वं वर्तते, त एतदपि न वक्तव्यम्। तात्पर्यं वर्तते यत् किरणत्वरूपं यत् गुणत्वरूपम् उपमेयतावच्छेदकं यत् वर्तते, तस्मात् भिन्नम् अत्र उपमानतावच्छेदकं किरणत्वं वर्तते। तेन किरणत्वेन अवच्छिन्नत्वं किरणेषु भवति, अतः उपमेय भिन्नत्वम् अस्ति। एवमेव दोष रूपोपमेयतावच्छेदकं यत् दोषत्वं वर्तते दोष सामान्यं, तेन भिन्नं यत् वर्तते उपमानतावच्छेदकम् अंकत्वं, तेन अंकत्वेन अवच्छिन्नत्वम् अत्र अंके वर्तते। एतदेव तद्भिन्नत्वम् अस्ति। उपमेयतावच्छेदक भिन्न उपमानतावच्छेदकावच्छिन्नत्वं यदस्ति, तदेव तद्भिन्नत्वम् उपमेय भिन्नत्वम् अत्र विवक्षितम्। अतः उक्तपद्ये उपपादकोपमायां न दोषः इति यदि स्वीक्रियते, तर्हि अपैदीक्षितेन उच्यते एतदपि समीचीनं नास्ति। एवं सति रसनोपमायां उपमा लक्षणस्य व्याप्ति अव्याप्ति भवति। रसनोपमापि उपमा एव वर्तते।
सापि संग्राह्या वर्तते उपमायामेव तत्र अव्याप्तिः भवति। तत्र एकम् उदाहरणं दीयते। अनवरत कनक वितरण घृत जललव कर तरंगितार्थिततेः भणितिरिव मतिः मतिरिव चेष्टा चेष्टेव कीर्तिः अति विमला। तत्र कस्यचित् राज्ञः वर्णनं वर्तते। राजा निरन्तरं स्वर्णदानं करोति, तो स्वर्णदानाय संकल्पार्थं करे जलं गृह्णाति। तो जलस्य बिन्दुमात्रम् एव करे दृष्ट्वा अनेके याचकाः याचकानां पंक्तयः अनेकाः तरंगिताः भवन्ति, चंचलाः भवन्ति, झटिति ते आगच्छन्ति अहमहमिकया कि मह्यं पूर्वं देहि इत्यादि रूपेण। तर्हि यत्र उक्तम् अनवरतं यत् वर्तते निरन्तरं कनकस्य वितरणं दानं तेन घृतं घृतं यदस्ति जलं तस्य जलस्य यह लवः अथवा लवाः कणाः सन्ति तैः लवैः युक्तः यः करः वर्तते राज्ञः हस्तः तेन करेण तरंगिताः याचनार्थं उत्कंठीकृताः चपलीकृताः अर्थिनां याचकानां ततयः पंक्तयः येन तस्य राज्ञः। एतादृशः यः राजा वर्तते यः निरन्तरं कनकं दातुं स्वहस्ते यदा जललवं गृह्णाति तर्हि अनेके अर्थिनः याचकाः यस्य समीपम् आयान्ति कि मह्यं देहि इति। तस्य राज्ञः भणितिः या भवति उक्तिः, सा उक्तिः कीदृशी भवति तो मतिः इव वर्तते। राज्ञः मतिः कीदृशी अस्ति तो भणितिः इव। यथा राजा वदति तथा तस्य मतिः, अर्थात राज्ञः मतिः भणितिः इव अस्ति, तस्य उक्तिः इव अस्ति। यथा बुद्धि तदा तथा तस्य वचनम् विवेकयुक्तम्। अस्मिन् अत्र मतिः वर्तते उपमेया, भणितिः अस्ति उपमानम्। पुनः अग्रे वर्तते मतिरिव चेष्टा, तस्य चेष्टा मतिः इव वर्तते, राज्ञः बुद्धिः इव वर्तते। अत्र मतिः वर्तते उपमानम्, चेष्टा वर्तते उपमेया। पुनः अग्रिमं वर्तते चेष्टा इव कीर्तिः। तस्य राज्ञः चेष्टा यथा अस्ति तथैव कीर्तिः वर्तते। तो अत्र कीर्तिः उपमानं वर्तते, चेष्टा वर्तते, कीर्तिः वर्तते उपमेया, चेष्टा अस्ति उपमानम्। अति विमला इति साधारण धर्मवाचकः शब्दः वर्तते। अर्थात राज्ञः मतिः भणितिः इव अति विमला अस्ति, स्वच्छा वर्तते, निर्मला। राज्ञः चेष्टायपि मतिः इव अति निर्मला वर्तते। एवं राज्ञः कीर्तिः अपि चेष्टा इव
अति विमला अस्ति, स्वच्छा अस्ति, एतद् वर्णनम् अत्र विहितम्। तत्र रसनोपमा वर्तते। रसनोपमायां पूर्ववाक्ये यद् उपमेयं भवति तत् उत्तरस्मिन् वाक्ये उपमानं भवति। तो पूर्व पदार्थस्य उत्तरोत्तर वाक्ये उपमानता यत्र भवति तत्रापि रसनोपमा भवति। एवं अत्र रसनोपमा वर्तते। पूर्ववाक्ये मतिः उपमेया आसीत्, तदनन्तरं द्वितीये वाक्ये मतिः उपमानं जाता, द्वितीये वाक्ये चेष्टा उपमेया वर्तते। तर्हि तृतीये वाक्ये चेष्टा उपमानं जाता, कीर्तिः उपमेया वर्तते। तत्र अत्र रसनोपमा अस्ति। तर्हि रसनोपमायां विचारः यदि क्रियते तर्हि अप्पय्य दीक्षितः वदति यत् भणितिरिव मतिः इत्यत्र मतिः उपमेया आसीत्, तो उपमेयतावच्छेदकं मतित्वम् एव वर्तते। अग्रिमवाक्ये मतिः उपमानं वर्तते, तत्र उपमानता भवति, अतः उपमानतावच्छेदकम् अपि तत्र मतित्वम् एव वर्तते। पुनः चेष्टा उपमेया वर्तते, तो उपमेयतावच्छेदकं चेष्टात्वम् अस्ति। अग्रिमे वाक्ये चेष्टा उपमानं भवति, अतः उपमानतावच्छेदकं चेष्टात्वम् एव वर्तते। अत्र उपमेयतावच्छेदकस्य उपमानतावच्छेदकस्य च भेदः नास्ति, अतः उपमेयतावच्छेदक भिन्नत्वम् अत्र नास्ति। अतः रसनोपमायां विद्यानाथ लक्षणस्य अव्याप्तिः स्यात्। तस्मात् कारणात् अत्र भिन्नेन इति पदं न ज्ञेयम् इति रसनोपमायाम् अव्याप्तेः मतित्वादि उपमानतावच्छेदकानां मतित्वादि यत् उपमानतावच्छेदकं वर्तते, मतित्वं चेष्टात्वं उपमानतावच्छेदकं वर्तते। एवं उपमेयतावच्छेदकम् अपि तदेव वर्तते। तो उपमेयतावच्छेदकात् भिन्नत्वस्य अभावः वर्तते। अतः रसनोपमायाम् अव्याप्ति भवति। एवं विद्यानाथेन स्वकीये उपमालक्षणे अन्येन इति पदेन बोध्यस्य उपमानस्य भिन्नेन इति पदं यत् प्रयुक्तम्, उपमाने उपमेय प्रतियोगिकः भेदः यः उक्तः स समीचीनः नास्ति, भिन्नेन इति कथनम् उचितं नास्ति। यतः उपपादिका जा उपमा तत्र अव्याप्तिः भवति। एवं यदि अवच्छेदक भेदेन द्वयोः भेदः स्वीक्रियते तर्हि रसनोपमायाम् अतिव्याप्ति भवति। यतः तत्र उपमेयतावच्छेदकम् उपमानतावच्छेदकं च एकमेव भवति। एवं दोषद्वयं यदत्र उक्तम्, अर्थात दोषस्तु एक एव वर्तते, अव्याप्तिः। तत्र रसनोपमायाम्
पादकोपमाया इति। पुनश्च भिन्नेन इति पदप्रयोगेन एकदा इति पदप्रयोगस्य व्यर्थता भवति, परस्परोपमायाम् अव्याप्ति भवति, अभिन्न धर्मिकायाम् उपमायाम् अव्याप्ति भवति। एतत् अग्रे प्रतिपादयिष्यते इति।